Please like, share, and comment. Like to show your support. Comment below. We would love to hear your thoughts. Share this video with friends who might enjoy it too. Subscribe and turn on notifications so you never miss an update. Your support means a lot for us. Thank you. इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः जतिन शर्मा। आदौ मुख्य वार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना 10 राज्येषु 2 केन्द्रशासितप्रदेशयोः च स्वामित्वयोजनायाः अन्तर्गतं 65 लक्षाधिकं सम्पत्तिपत्राणि वितरितानि। इयं योजना भूमिप्रबन्धने ग्रामीणसमुदायानां शक्तीकरणाय महत्वपूर्णा अस्तीति प्रधानमन्त्री अवोचत्। प्रधानमन्त्री नरेन्द्रमोदी श्वः मन की बात इत्येतस्य कार्यक्रमस्य 18अधिकैकशततमे संस्करणे देशवासिभिः साकं विचारविनिमयं करिष्यति। 70 सदस्यात्मिकायाः दिल्ली विधानसभायाः निर्वाचनार्थम् आहत्य 21,500 नामाङ्कनानि पञ्जीकृतानि। गजायुद्धविरामाय बन्धकानां विमुक्तये च हमासेन सह जातायाः सन्धेः प्रथमे सोपाने इस्राएल देशः 35,700 संख्यकान् फिलिस्तीनदेशीयान् बन्धकान् विमोचयिष्यति। अपि च खोखो इति विश्वचषक प्रतिस्पर्धायाम् अद्य भारतीय पुरुष महिला दले उपान्त्यचक्राय क्रीडिष्यतः। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्री नरेन्द्र मोदी अद्य दृश्य श्रव्य परान्तर्जालीय माध्यमेन सम्पत्स्वामिभ्यः स्वामित्वयोजनान्तर्गतं 65 लक्षाधिकानि सम्पत्तिपत्रकानि वितरितवान्। 10 राज्यानां 2 केन्द्रशासितप्रदेशयोः 50 सहस्राधिकेषु ग्रामेषु सम्पत्तिपत्रकानि वितरितानि। अवसरेऽस्मिन् प्रधानमन्त्रिणा प्रोक्तं यत् ग्रामीण अर्थव्यवस्थायै इदम् ऐतिहासिकं दिनं वर्तते। तेनोदीरितं यत् स्वामित्वयोजनायाः क्रियान्वयनानन्तरं विगतेषु 25 लक्षाधिक 2 कोट्यधिकानि सम्पत्तिपत्राणि निस्सारितानि सन्ति। एक आकलन है कि सभी गांवों में प्रॉपर्टी कार्ड बनने के बाद 100 लाख करोड़ रुपए से ज्यादा की आर्थिक गतिविधि का रास्ता खुल जाएगा। लाभार्थिभिः सह संवादक्रमे श्रीमोदिना प्रोक्तं यत् सम्पत्तेः प्रलेखपत्राणामभावः विशिष्ट समस्या वर्तते। एताः समस्याः विवादास्पदाः भवितुमर्हन्ति। तेनोदीरितं यत् सम्पत्तेः उचितप्रलेखपत्रैः वित्तालयेषु ऋणप्राप्तौ सरलता भविष्यति। सहैव तेन कथितं यत् सम्पत्तेः प्रलेखपत्राणि देशे शतलक्षकोटिरूप्यकाणाम् आर्थिकक्षमताम् उद्घाटयिष्यन्ति। स्वामित्व योजना से गांव के विकास की प्लानिंग और उस पर अमल अब काफी बेहतर हो रहे हैं। आज हमारे पास स्पष्ट नक्शे होंगे तो विकास के काम की प्लानिंग भी सटीक होगी। अब प्रॉपर्टी राइट्स मिलने से ग्राम पंचायतों की मुश्किलें भी दूर होगी। प्रधानमन्त्रिणा कथितं यत् स्वामित्वयोजनायां ग्रामीण अर्थव्यवस्था विकासस्य मुख्यस्तम्भः भविष्यति। श्रीमोदिना कथितं यत् प्रशासनेन भूम्यभिलेखानां प्रविधिकरणे अपि कार्यं विधीयते। तेन प्रोक्तं यत् विगतेषु 17 वर्षेषु देशे 98% भूम्यभिलेखानां प्रविधिकरणं समभवत्। तेन एतदपि प्रोक्तं यत् सम्पत्तेः अधिकारप्रापणेन ग्रामपञ्चायतानामपि समस्याः दूरीभविष्यन्ति। सहैव वैधसम्पत्तिप्रलेखैः आपत्स्थितौ सम्पत्तेः स्वामित्व प्रदर्शनमपि सरलीभविष्यति। प्रधानमन्त्री नरेन्द्र मोदी श्वः 11 वादने स्वीये मन की बात इत्येतस्मिन् कार्यक्रमे देशवासिभिः साकं विचारविनिमयं करिष्यति। मन की बात इत्यस्य मासिक कार्यक्रमस्य इदं 18अधिकैकशततमं संस्करणं भविष्यति। अस्य कार्यक्रमस्य प्रसारणम् आकाशवाणी दूरदर्शनयोः सर्वाभिः वाहिनीभिः भविष्यति। अयं कार्यक्रमः आकाशवाणी दूरदर्शन प्रधानमन्त्री कार्यालय सूचना प्रसारण मन्त्रालयानां यूट्यूब वाहिनीष्वपि द्रष्टुं शक्यते। प्रधानमन्त्रिणः सम्बोधनानन्तरम् अयं कार्यक्रमः क्षेत्रीय भाषासु अपि प्रसारयिष्यते।
70 सदस्यात्मिकायाः दिल्ली विधानसभायाः निर्वाचनार्थम् आहत्य 21,500 नामाङ्कनानि पञ्जीकृतानि। निर्वाचनानुयोगानुसारि ह्यः नामाङ्कनस्य अन्तिमदिने 80,600 नामाङ्कनपत्राणि समङ्कितानि। आयोगेन प्रोक्तं यत् नवदिल्ली विधानसभा क्षेत्रे सर्वाधिक नामाङ्कनपत्राणि पञ्जीकृतानि वर्तन्ते। एतस्मै आसनाय आहत्य 39 प्रत्याशिभिः 40 नामाङ्कनपत्राणि अपूर्यन्त। आम आदमी पार्टीति दलस्य राष्ट्रिय संयोजकः अरविन्द केजरीवालः भाजपेति दलस्य परवेश वर्माणं तथैव कांग्रेस दलस्य संजीव दीक्षितं च विरुध्य निर्वाचनद्वन्द्वे भागं भजिष्यति। आयोगेन एतदपि प्रोक्तं यत् 18 प्रत्याशिभिः कालकाजीति आसनात् 28 नामाङ्कनपत्राणि प्रपूरितानि सन्ति। यतः वर्तमान मुख्यमन्त्री आतिशी भाजपायाः रमेश विधुड़ी कांग्रेसस्य अलवा लाम्बा इत्येतञ्च निर्वाचनद्वन्द्वे सम्मुखीकरिष्यति। नामाङ्कनपत्राणाम् अनुसन्धेयकार्यं जायमानमस्ति। नामाङ्कन प्रत्यावर्तनस्य अन्तिमतिथिः अस्य मासस्य 20 दिनाङ्कं यावत् वर्तते। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। सम्प्रति श्रूयन्ताम् कुम्भसम्बद्धाः वार्ताः प्रवाचिकया निधिना सह। आध्यात्मिक संगम नगरे प्रयागराजे श्रद्धालवः तीर्थयात्रिणश्च अधुना आकाशवाण्याः महाकुम्भ सम्बद्धाः कुम्भवाणी वार्ताः सार्वजनिक सम्बोधन प्रणाल्याः माध्यमेन श्रोतुं शक्नुवन्ति। अद्य प्रातःकाले 8:30 कुम्भवाणी वार्ता प्रसारणं महाकुम्भनगर्यां सार्वजनिक सम्बोधन प्रणाली माध्यमेन जातम्। अनेन पदक्षेपेण श्रद्धालुभ्यः तीर्थयात्रिभ्यश्च मेलक सम्बद्धानां विविध क्रियाकलापानां सूचनां प्रदास्यति। 10 निमेषात्मिकीयाः इयं कुम्भवाणी वार्ताः प्रातःकाले 8:30 मध्याह्ने 2:30 अपरत्र सायंकाले 8:30 प्रसार्यन्ते। अस्याः कुम्भवाणी नामाख्यायाः वाहिन्याः शुभारम्भः अस्य मासस्य 10 दिनाङ्के प्रयागराजे उत्तरप्रदेशस्य मुख्यमन्त्रिणा योगी आदित्यनाथेन केन्द्रीय सूचना प्रसारण राज्यमन्त्रिणा डॉ एल मुरुगन इत्यनेन च कृतः। महाकुम्भाय समर्पिता इयं कुम्भवाणी फरवरी मासस्य 26 दिनाङ्कं यावत् प्रचलिष्यति। अत्रावधौ उत्तरप्रदेशस्थे तीर्थराजे प्रयागराजे प्रचल्यमाने दिव्यानुष्ठाने महाकुम्भे बृहत्तमायां संख्यायां श्रद्धालवः समायान्ति। अपि च त्रिवेणी संगमे पवित्रावगाहनं कुर्वन्ति इति। शुभावसरेऽस्मिन् रक्षामन्त्री राजनाथ सिंहः अपि संगमे पुण्यावगाहनं समाचरितवान्। पवित्र स्नानानन्तरं कृतार्थः अनुभूयते मया इत्यपि सः उक्तवान्। अग्रे च कथितवान् यत् इदं हि खलु भारतीय सांस्कृतिक सनातन धर्मस्य आध्यात्मिक अनुभूतेः च पवित्र पर्व विद्यते इति। भारतामेरिकादेशाभ्याम् एकस्मिन् सहभागिता ज्ञापनपत्रे हस्ताक्षरं कृतम्। एतत् सन्धिपत्रम् आन्तर्जालिकापराधनिरीक्षणे सहयोगसूचनयोः विवरणेन सम्बद्धं वर्तते। गजायुद्धविरामाय बन्धकानां विमुक्तये च हमासेन सह जातायाः सन्धेः प्रथमे सोपाने इस्राएल देशः 35,700 संख्याकान् फिलिस्तीदेशीयान् बन्धकान् विमोचयिष्यति। मलेशियायामद्य द्वितीया आईसीसी अंडर 19 इति महिला क्रिकेट विश्व चषक स्पर्धा समारब्धा। प्रथमे द्वन्द्वे ऑस्ट्रेलिया दलेन स्कॉटलैंड दलं 9-2 पराजितम्। खो खो इति विश्व चषक प्रतिस्पर्धायाम् अद्य भारतीय पुरुष महिला दले उपान्त्यचक्राय क्रीडिष्यतः। भारतीय महिला दलमद्य सायं नवदिल्ल्याः इंदिरा गांधी आन्तरिक क्रीडाङ्गणे दक्षिणाफ्रीका दलेन सह स्पर्धिष्यति। तदनु भारतीय पुरुषदलमपि दक्षिणाफ्रीकायाः पुरुषदलेन सह स्पर्धां करिष्यति। प्रियाः श्रोतारः, संस्कृत जगता सम्बद्धैः विभिन्न क्रियाकलापैः संवलितस्य
संस्कृत साप्ताहिकीति विशिष्टकार्यक्रमस्य प्रसारणम् आकाशवाण्याः FM गोल्ड प्रवाहिकातः रविवासरे मध्याह्ने 1:30 भविष्यति इति वार्ताः। Please like, share and comment. Like to show your support. Comment below. We would love to hear your thoughts. Share this video with friends who might enjoy it too. Subscribe and turn on notifications so you never miss an update. Your support means a lot for us. Thank you.